शालाकर्म अन्यत् स्थण्डिले लौकिकाग्नि प्रतिष्ठाप्य तत्र आज्यसंस्कारान् कृत्वा आग्नेयादिक्रमेणा वटमभिजुहुयात्। ओम अच्युताय भौमाय स्वाहा। इदम् अच्युताय भौमाय नमः। एवं चतुर्षु अवटेषु होम। ततः स्तम्भोच्छ्रयणम्। ओम इमामुच्छ्रयामि भुवनस्य नाभिं वसुधरधारां प्रतरणीं वसूनाम् इहेव ध्रुवां निमिनोमि शालां क्षेमे तिष्ठतु घृतमुक्ष्यमाणाम् अश्वावती गोवती श्रुणतावत्युच्छ्रयस्व महते सौभगाय। आत्वा शिशुरा क्रन्दत्वा गावो धेनवो वास्यमानाः। आत्वा कुमारस्तरुण आवत्सो जगदेः सह। आत्वा परिश्रुतः कुम्भ आदघ्नः कलशे रूप। क्षेमस्य पत्नी बृहति सुवासा रयिं नो देहि सुभगे वीर्यम्। अश्वावद गोमदूर्ज स्वत्पर्णन् वनस्पतेरिव। अभिनः पूरयतां रयिरिदमनुश्रेयो वसानः। एवं चतुर्कोणेषु होम। प्रतिस्तंभे मंत्रपाठ। स्तंभाय नमः। सर्वोपचारार्थे गंधाक्षतपुष्पाणि समर्पयामि। पुराणोक्तं मंत्र। मृत्युलोकस्य चाधारां वसूनां रक्षिका तथा शालाधारा मीमांस्तूणामिताम् उच्छ्रापयाम्यहं। स्थापयाम्यत्र वेशालां ध्रुवां सुखकरीमहं। सुखं चास्मान् प्रयच्छन्तु क्षेमे तिष्ठतु सर्वदा। अश्वयुक्ता च गोयुग्वे शाले त्वं भव सर्वदा। सत्यवाक्यं वति भूया महते सौभगाय च। निवासार्थं च क्रतुः वे उच्छ्रयस्वा विनाशिनी। तामधिष्ठाय शिशवो हयाक्रन्दन्तु स्वमातरं। पानार्थं स्तन्यपयसः परस्परमुदान्विताः। समानवयसो बालान् क्रीडार्थं घोषयन्तु च त्वामतीतयेव बालास्तु कुमारा अपि हा पिताः। तारुण्यां च सदा प्राप्य शास्त्रघोष प्रकुर्वताम् इति प्रतिस्तंभे पाठकार्यः।